सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्षीय मामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्षीय मामृतात् ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सेदसादनम् ॐ महागणाधिपतये नमः। श्रीगुरुभ्यो नमः। हरिः ॐ। श्रीललिता सहस्रनामस्तोत्रम् ध्यानम्। अरुणां करुणातरङ्गिताक्षीं धृतपाशाङ्कुशपुष्पबाणचापाम् अणिमादिभिरावृतां मयूखैः अहमित्येव विभावये भवानीं। ध्यायेत्पद्मासनस्थां विकसितवदनां पद्मपत्रायताक्षीं हेमाभां पीतवस्त्रां करकलितलसद्धेम पद्मां वराङ्गीं सर्वालङ्कारयुक्तां सततमभयदां भक्तनम्रां भवानीं श्रीविद्यां शान्तमूर्तिं सकलसुरनुतां सर्वसम्पत्प्रदात्रीम्। श्रीमाता श्रीमहाराज्ञी श्रीमत्सिंहासनेश्वरी चिदग्निकुण्डसम्भूता देवकार्यसमुद्यता उद्यद्भानुसहस्राभा चतुर्बाहुसमन्विता रागस्वरूपपाशाढ्या क्रोधाकाराङ्कुशोज्ज्वला मनोरूपेक्षुकोदण्डा पञ्चतन्मात्रसायका निजारुणप्रभापूरमज्जद्ब्रह्माण्डमण्डला चम्पकाशोकपुन्नागसौगन्धिकलसत्कचा कुरुविन्दमणिश्रेणी कनक्कोटीरमण्डिता अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता मुखचन्द्रकलङ्काभमृगनाभिविशेषका वदनस्मरमाङ्गल्यगृहतोरणचिल्लिका वक्त्रलक्ष्मीपरीवाहचलन्वीनाभलोचना नवचम्पकपुष्पाभनासा दण्डविराजिता ताराकान्तितिरस्कारिनासाभरणभासुरा कदम्बमञ्जरे क्लुप्तकर्णपूरमनोहरा ताटङ्कयुगलीभूततपनोडुपमण्डला पद्मरागशिलादर्शपरिभाविकपोलभूः नवविद्रुमबिम्बश्रीन्यक्कारिरदनच्छदा शुद्धविद्याङ्कुराकारद्विजपङ्क्तिद्वयोज्ज्वला कर्पूरवीटिकामोदसमाकर्षद्दिगन्तरा निजसल्लापमाधुर्यविनिर्भत्सितकच्छपि मन्दस्मितप्रभापूरमज्जत्कामेशमानसा अनाकलितसादृश्यचुबुकश्रीविराजिता कामेशबद्धमाङ्गल्यसूत्रशोभितकन्धरा कनकाङ्गदकेयूरकमनीयभुजान्विता रत्नग्रैवेयचिन्ताकलोलमुक्ताफलान्विता कामेश्वरप्रेमरत्नमणिप्रतिपणस्तनी नाभ्यालवालरोमालिलताफलकुचद्वयी लक्ष्यरोमलताधारता समुन्नेयमध्यमा स्तनभारदलन्मध्यपट्टबन्धवळित्रया अरुणारुणकौसुम्भवस्त्रभास्वत्कटीतटी रत्नकिङ्किणिकारम्यरचनादामभूषिता कामेशज्ञातसौभाग्यमार्दवोरुद्वयान्विता
माणिक्यमकुटाकारजानुद्वय विराजिता इन्द्रगोपपरिक्षिप्तस्मरतूणाभजङ्घिका गूढगुल्फा कूर्मपृष्ठजयिष्णुप्रपदान्विता नखदीधिति सञ्चन्ननमज्जनतमो गुणा पदद्वयप्रभाजालपराकृतसरोरुहा शिञ्जानमणिमञ्जीरमण्डितश्रीपदाम्बुजा मराळी मन्दगमना महालावण्यसेवधिः सर्वारुणालवद्याङ्गी सर्वाभरणभूषिता शिवकामेश्वराङ्कस्था शिवा स्वाधीनवल्लभा सुमेरुमध्यशृङ्गस्था श्रीमन्नगरनायिका चिन्तामणिगृहान्तस्था पञ्चब्रह्मासनस्थिता महापद्माटवी संस्था कदम्बवनवासिनी सुधासागरमध्यस्था कामाक्षी कामदायिनी देवर्षिगणसङ्घातस्तूयमानात्मवैभवा भण्डासुरवधोद्युक्तशक्तिसेना समन्विता सम्पत्करी समारूढ सिन्धुरं व्रजसेविता अश्वारूढाधिष्ठिताश्वकोटिकोटिभिरावृता चक्रराजरथारूढ सर्वायुधपरिष्कृता हर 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 नमः पार्वती पतये हर हर महादेव बोलो श्री वरसिद्धि विनायक मूर्ति की ध्रुवं ते राजा वरुणो ध्रुवं देवो बृहस्पति ध्रुवं द इन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवं पर्वतैवा विचाजले इन्द्र इवेह ध्रुव राष्ट्रमुदारया अभितिष्ठभृतल्यतः हरे सन्तु शत्रवः वृत्र इव वृत्रः तिष्ठति भजरगिल्पदेवाः तां विश्वरूपा पशवो वदन्ते मन्द्रेशमूर्धं जुहाना हेतुर्वाहस्वानुपदुष्टतैतु देवी सरस्वती वाजे भल्वाजिनीवती श्री महासरस्वत्यै नमः श्री गुरुभ्यो नमः हरि ओम सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम् गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुसाक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः सद्गुरुचरणारविन्दाभ्यां नमः ओम श्रीकान्तद्रिहिणोपमण्डुतपनः स्कन्देन्द्रनन्द्यादयः प्राचीना गुरवोऽपि यस्य करुणा लेसाद्यदा गौरवम् तं सर्वादिगुरुं मनोज्ञवपुषं मन्दस्मितालङ्कृतं चिन्मुद्राङ्कित बुद्धपाणिनलिनं नाम कैवल्यफलदायिन्यै नमः त्रिपुरायै नमः वां त्रिदशैश्वर्यायै नमः त्रिदशेश्वर्यै नमः वां त्रिमूर्त्यै नमः त्रिदशेश्वर्यै नमः वां त्र्यक्षरयै नमः दिव्यगन्धाढ्यायै नमः सिन्दूरतिलकाञ्चितायै नमः उमायै नमः ॐ शैलेन्द्रतनयायै नमः नमः ॐ गन्धर्वसेवितायै नमः विश्वगर्भायै नमः ॐ स्वर्णगर्भायै नमः ॐ वरदायै नमः ॐ वागधीश्वर्यै नमः ॐ ध्यानगम्यायै नमः ॐ अभयच्छेद्यायै नमः ॐ ज्ञानायै नमः ॐ ज्ञानविग्रहायै नमः ॐ सर्ववेदान्तसंवेद्यायै नमः ॐ सच्चिदानन्दस्वरूपिण्यै नमः लोपामुद्रार्चितायै नमः लीलागर्भब्रह्माण्डमण्डलायै नमः अदृश्यायै नमः दृश्यरहितायै नमः विज्ञाने नमः
नमः ॐ राम्यै नमः ॐ ब्रह्मानन्दायै नमः ॐ बलिप्रियायै नमः ॐ भाषारूपायै नमः ॐ बृहत्सेनायै नमः ॐ भावाभावविवर्जितायै नमः ॐ स्वाराध्यायै नमः ॐ शुभकर्यै नमः ॐ शोभनाशुलभागत्यै नमः ॐ राजराजेश्वर्यै नमः ॐ राज्यदायिन्यै नमः ॐ राज्यवल्लभायै नमः ॐ राजकृपायै नमः ॐ राजपीठनिवेशितनिजाश्रितायै नमः ॐ राज्यलक्ष्मी नमः ॐ कोशनाथायै नमः ॐ चतुरङ्गबलेश्वर्यै नमः ॐ साम्राज्यदायिन्यै नमः ॐ सन्धायै नमः ॐ सागरमेखलायै नमः ॐ दीक्षायै नमः ॐ दैत्यशमन्यै नमः ॐ सर्वलोकवसङ्गयै नमः ॐ सर्वार्थदात्र्यै नमः ॐ सावित्र्यै नमः ॐ सच्चिदानन्दरूपिण्यै नमः ॐ वेदमालापरिच्छिन्नायै नमः ॐ सर्वगायै नमः शम्भुमोहिन्यै नमः ॐ सरस्वत्यै नमः ॐ शास्त्रमय्यै नमः ॐ गुहाम्बायै नमः ॐ गुह्यरूपिण्यै नमः ॐ सर्वोपाधिविनिर्मुक्तायै नमः ॐ सदाशिवपतिव्रतायै नमः ॐ सम्प्रदायेश्वर्यै नमः ॐ साधुवे नमः ॐ यै नमः ॐ गुरुमण्डलरूपिण्यै नमः ॐ कुलोत्तीर्णायै नमः ॐ भगाराध्यायै नमः ॐ मायायै नमः ॐ मधुमत्यै नमः ॐ मह्यै नमः ॐ गणाम्बायै नमः ॐ गुह्यकाराध्यायै नमः ॐ कोमलाङ्ग्यै नमः ॐ गुरुप्रियायै नमः ॐ तन्त्रायै नमः ॐ सर्वतन्त्रेश्यै नमः ॐ दक्षिणामूर्तिरूपिण्यै नमः ॐ सनकादिसमाराध्यायै नमः ॐ शिवज्ञानप्रदायिने नमः ॐ चित्कलायै नमः ॐ आनन्दकलिकायै नमः ॐ प्रेमरूपायै नमः ॐ प्रियङ्कर्यै नमः ॐ नामपारायणप्रियायै नमः ॐ गन्धिविद्यायै नमः ॐ नटेश्वर्यै नमः ॐ विद्याजगदधिष्ठानायै नमः ॐ मुक्तिदायै नमः ॐ मुक्तिरूपिण्यै नमः ॐ लास्यप्रियायै नमः ॐ वयकर्यै नमः ॐ लज्जायै नमः ॐ ब्रह्मवादिमन्दिरायै नमः ॐ भगवदावसुधापुष्ट्यै नमः ॐ पावारण्यसमानलायै नमः ॐ दौर्भाग्यचूडायै नमः ॐ जलाद्वान्तविप्रभायै नमः ॐ भाग्याब्धिचन्द्रिकायै नमः ॐ भक्तचित्तकेलिधनाघनायै नमः ॐ रोगपर्वतसम्भोरये नमः ॐ प्रद्युतारुढार्यायै नमः ॐ महेश्वर्यै नमः ॐ महाकार्यै नमः ॐ महाग्रासायै नमः ॐ महाशनायै नमः ॐ अपर्णायै नमः ॐ चण्डिकायै नमः ॐ चण्डमुण्डासुरनिषूदिन्यै नमः ॐ
सच्चिदानन्दरूपायै नमः सामरस्य परायणायै नमः ॐ कपर्दिन्यै नमः ॐ कलाबालायै नमः ॐ कामधुवे नमः ॐ कामरूपिण्यै नमः ॐ कलानिधये नमः ॐ काव्यकलायै नमः ॐ रसज्ञायै नमः ॐ रससेवकये नमः ॐ पुष्टायै नमः ॐ पुरातनायै नमः ॐ गोजायै नमः ॐ पुष्करायै नमः पुष्करेक्षणायै नमः ॐ परस्मै ज्योतिषे नमः ॐ परस्मै धामे नमः ॐ परमाणवे नमः ॐ परात्परायै नमः ॐ पाशहस्तायै नमः ॐ पादहन्त्रे नमः ॐ परमन्त्रविभेदिन्यै नमः ॐ मूर्तायै नमः ॐ अमूर्तायै नमः ॐ नित्यतृप्तायै नमः ॐ मुनिमानसहंसिकायै नमः ॐ नित्यव्रतायै नमः ॐ सच्चरूपायै नमः ॐ सर्वान्तर्यामिन्यै नमः ॐ सत्यै नमः ॐ मान्ये नमः ॐ ब्रह्मणे नमः ॐ जनन्यै नमः ॐ बहुरूपायै नमः ॐ उदाक्षितायै नमः ॐ प्रसवित्र्यै नमः ॐ प्रदण्डायै नमः ॐ आज्ञायै नमः ॐ प्रतिष्ठायै नमः ॐ प्रकटाकृतये नमः ॐ प्राणेश्वरे नमः ॐ प्राणधात्र्यै नमः ॐ पञ्चाशत्पीठरूपिण्ये नमः ॐ विशृङ्खलायै नमः ॐ विविक्तस्तायै नमः ॐ वीरमात्रे नमः ॐ विगतप्रसवे नमः ॐ मुकुन्दायै नमः ॐ मुक्तिनिलयायै नमः ॐ मूलविग्रहरूपिण्यै नमः ॐ भावर्यायै नमः ॐ भवरोगज्ञै नमः ॐ भवचक्रप्रवर्तिन्ये नमः ॐ छन्दस्सारायै नमः ॐ शास्त्रधारायै नमः ॐ मन्त्रसारायै नमः ॐ गदाधरये नमः ॐ उदारकीर्त्यै नमः ॐ उद्दामवैभवायै नमः ॐ वर्णरूपिण्यै नमः ॐ जनमृतजनार्दनविश्रान्तिदायिन्ये नमः ॐ सर्वोपनिषदद्दुष्टायै नमः शान्तिनिलयात्मिकायै नमः ॐ गम्भीरायै नमः ॐ गजानन्दायै नमः ॐ गर्वितायै नमः ॐ गानलोलुपायै नमः ॐ कल्पनाहितायै नमः ॐ काष्ठायै नमः ॐ परान्तायै नमः ॐ कान्तार्थविग्रहायै नमः ॐ कार्यकारणनिर्मुक्तायै नमः ॐ कामकेलितरङ्गितायै नमः ॐ कनत्कनकताटङ्गायै नमः ॐ लीलाविग्रहधारिण्यै नमः अजायै नमः गजविनिर्मुक्तायै नमः ॐ क्षिप्रप्यै नमः ॐ क्षिप्रप्रसादिन्यै नमः ॐ नर्मससाराध्यायै नमः ॐ महिर्मुखसुदुर्लभायै नमः ॐ त्रयै नमः ॐ त्रिवर्गनिलयायै नमः ॐ त्रिष्ठायै नमः ॐ त्रिपुरमालिन्ये नमः ॐ निरामयायै नमः ॐ निरालम्बायै नमः ॐ स्वात्मारामायै नमः ॐ सुधासिद्धे नमः ॐ संसारपङ्गनिर्मग्नसमुद्धरणपण्डितायै नमः ॐ यज्ञप्रियायै नमः ॐ यज्ञकर्त्र्यै नमः ॐ विरमालस्वरूपिण्ये नमः ॐ धर्माधायै नमः ॐ धनाध्यक्षायै नमः ॐ धनधान्यविवर्धिन्यै नमः ॐ विप्रप्रियायै नमः ॐ विप्ररूपायै नमः ॐ विश्वभ्रमलकारिण्ये नमः ॐ विश्वग्रासायै नमः ॐ विद्रुमाभायै नमः ॐ वैष्णव्यै नमः ॐ विद्रुमाविण्ये नमः
नमः వైందవాసనాయై నమః ॐ तत्त्वाधिकायै नमः తత్వమయ్యై నమః ॐ तत्त्वार्थस्वरूपिण्यै नमः సామగానప్రియాయై నమః ॐ सौम्यायै नमः సదాశివకుటుంబిన్యై నమః ॐ सर्गापसर्गमार्गस्थायै नमः సర్వాభంగనివారణాయ నమః ॐ स्वस्तायै नमः స్వభావమధురాయై నమః ॐ धीरायै नमः వేదసమర్చితాయై నమః ॐ चैतन्यार्घ्यसमाराध्यायै नमः శైలంజకుసుమప్రియాయై నమః नमः ఓం సదా దుష్టాయై నమః ॐ करुणादित्यपादायै नमः దక్షిణాధ్యాయై నమః ॐ परस्मेरमुखाम्बुजायै नमः గౌరీదేవాయ నమః अर्घकैवल्यपददायिन्यै नमः స్తోత్రప్రియాయై నమః स्तुतिमत्यै नमः శృతిసంస్కృతవైభవాయై నమః मनस्विन्यै नमः మానవర్త్యై నమః महेश्यै नमः మంగళాకృత్యై నమః विश्वमात्रे नमः జగద్ధాత్రే నమః विशालाक्ष्यै नमः విరాగిణ్యై నమః प्रगल्भायै नमः పరమోదారాయై నమః परामोदायै नमः మనోమయ్యై నమః व्योमकेश्यै नमः విమానస్థాయై నమః ॐ नमः వామకేశ్వరయై నమః ॐ पञ्चयज्ञप्रियायै नमः పంచప్రేత పంచాదిశాలిన్యై నమః ॐ पञ्चम्यै नमः పంచభూతేశ్యై నమః ॐ पञ्चसङ्ख्योपचारिण्यै नमः శాశ్వత్యై నమః ॐ शाश्वतैश्वर्यायै नमः శర్మదాయై నమః ॐ शम्भोहिन्यै नमः ధరాయై నమః ॐ धनसुदायै नमः ధన్యాయై నమః धर्मिण्यै नमः ధర్మవర్ధిన్యై నమః अतीतायै नमः గుణాతీతాయై నమః सर्वातीतायै नमः సమావిగాయై నమః मन्त्रोगकुसुमप्रख्यायै नमः బాలాయై నమః ॐ लीलाविनोदिन्यै नमः సుమంగళ్యై నమః ॐ सुखकर्यै नमः సురేషాధ్యాయై నమః सुवासिन्यै नमः సువాసింగర్జనప్రియాయై నమః आशोभनायै नमः సభానసాయై నమః बिन्दुदर्पणसन्तुष्टायै नमः मृदुवामिकायै नमः దశముద్రాసమారాధ్యాయై నమః జ్ఞానముద్రాయై నమః ॐ ज्ञानगम्
chanting the Kadgamala Archana, just offer the same Kunkumam or Mangalakshada, whatever you have it, rest of them, just offer the Devi Peetam. అతి మధుర జాపహస్తాం అపరిమితాం మోదపాన సౌభాగ్యాం అరుణాం అతిశయ కరుణాం అభినవ కుల సుందరీం వందే. ఓం ఇష్టదేవతాయై నమః. ఓం కులదేవతాయై నమః. ఓం శ్రీ మహాత్రిపుర సుందర్యై నమః. ఓం శ్రీ త్రిపుర సుందర్యై నమః. ఓం హృదయదేవ్యై నమః. ఓం శిరోదేవ్యై నమః. ఓం శిఖాదేవ్యై నమః. ఓం కవచదేవ్యై నమః. ఓం నేత్రదేవ్యై నమః. ఓం అస్త్రదేవ్యై నమః. ఓం కామేశ్వర్యై నమః. ఓం భగవాలిన్యై నమః. ఓం నిత్యకృష్ణాయై నమః. ఓం భేరుండాయై నమః. ఓం మన్నివాసాయై నమః. ఓం మహావజ్రేశ్వర్యై నమః.